श्रीगुरुभ्यो नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। विगतभागे वानराणां सेतुनिर्माणप्रक्रिया, सेतोः निर्माणाय स्वीकृतः व्यवधिः, तस्य अर्थात् सेतोः परिमाणम् इत्याद्यंशाः सविस्तरं दृष्टाः। अधुना अस्मिन् भागे इमे पञ्चांशाः परिशील्यन्ते। शुकसारणशार्दूलादीनां गूढचर्यम्। अग्रे रावणसम्मुखे चाराणां हरिसेनायाः रामबलस्य च प्रख्यापनं, रामसेनायाः व्यूहरचना, रावणस्य सीता प्रलोभनप्रयत्नः, हरिपृथन अर्थात् हरिसेनायाः समयो नाम नियमाः के, युद्धे कथं प्रवर्तनीयम् इति केचन नियमाः। एते पञ्च अंशाः भागेऽस्मिन् चर्च्यन्ते। पूर्वभागे यदा सेतुनिर्माणाय यदा वानरसेना प्रवृत्ता, तदानीमेव काचित् सङ्घटना अर्थात् सेतुनिर्माणावसरे रावणेन कश्चन चारः प्रेषितः। सोऽपि राक्षस एव। शुकः इति तस्य नाम, तस्य रूपमपि शुकवदेव भवति। सः शुकः वानरसेनां प्रविशति। वस्तुतः अयं शुकः रामसेनायां कुतः प्रेषितः इत्युक्तौ तत्र भेदोपायं कर्तुं निश्चिनोति रावणः। कथमिव? सुग्रीवं प्रति सन्देशं प्रेषयित्वा रामपक्षात् सः सुग्रीवः यथा विमुक्तो भवति तद्वत् कश्चन सन्देशः प्रेषणीयः इति तस्य उद्देश्यः। स एव आशयः शुकस्यापि अत्र चाररूपेण प्रविश्य सुग्रीवम् एकान्ते प्राप्य रावणवचनात् सन्देशप्रापणं तस्य उद्देश्यः। रावणः शुकम् एवमुक्त्वा प्रेषितवान् इति यत् रावणस्य वचनमिदं, त्वं मम भ्रातृसमोऽसि। त्वम् इत्युक्ते सुग्रीवः। अत्र भ्रातृसमोऽसि, यदि मया सीता अपहृता चेत् तव किं नष्टं जातमस्ति अधुना? तव सेना कथञ्चित् लङ्कां प्रवेष्टुं नार्हति, अतः किष्किन्धां प्रतिगम्यताम् इति रावणस्य सन्देशः सुग्रीवं प्रति। पूर्वमपि अस्माभिः चर्चितं, रामरावणयोर्युद्धे राजा सुग्रीवः न तु रामः। यदा तद्युद्धं प्रवृत्तं तदानीं रामस्य सविधे न राज्यमस्ति, न काचित् पदवी वर्तते। सः वनवासी। अतः सुग्रीवं पुरतः कृत्वा पुरस्कृत्यैव तद्युद्धं प्रवर्तते इति अस्माभिः अत्र अवगन्तव्यम्। अधुना शुकस्य उद्देश्यः कः इति वर्णनावसरे श्रीमद्रामायणे इमे श्लोकाः उक्ताः। शुकरावणयोर्मध्ये प्रवृत्तं सम्भाषणमिदं रावणः शुकं प्रति कथयति, सुग्रीवं ब्रूहि गत्वा सुराजानं वचनान् मम यथा सन्देशमक्लीबं श्लक्षणया परया गिरा। श्लक्षणया परया गिरा, गिरशब्दस्य शब्दः पदम् इत्यर्थः। उत्तमैः शब्दैः मम वचनात् एवं सुग्रीवं सन्देशं प्रापय इत्यर्थः। त्वं वै महाराजकुलप्रसूतो महाबलश्च ऋक्षरजःसुतश्च न कश्चनार्थस्तव नास्त्यनर्थस्तथापि मे भ्रातृसमो हरीश। मे भ्रातृसमो हरीश। हरीशः हरीणां कपीनाम् ईशः राजा सुग्रीवः। हे सुग्रीव, मम भ्रातृसमोऽसि, मम अनुजकल्पोऽसि इत्यर्थः। अग्रे कथयति च, अहं यद्यहरं भार्यां राजपुत्रस्य धीमतः किं तत्र तव सुग्रीव किष्किन्धां प्रतिगम्यतां। किं तत्र तव लाभं वा नष्टं वा नास्त्येव। यदि अहं राजपुत्रस्य धीमतः
श्रीरामस्य भार्याम् अहरं तर्हि तव न किमपि नष्टं जातं खलु। न हि इयं हरिभिर्लङ्का प्राप्तुं शक्या कथञ्चन, देवैरपि सगन्धर्वैः किं पुनर्नरवानरैः। देवैः वा गन्धर्वैः वा लङ्का आसादितुं प्राप्तुं न शक्या, तर्हि पुनः तत्र नरैः वा वानरैर्वा कथं प्राप्तुं शक्या। अतः भवतां या सेना वर्तते, वानरसेना, लङ्कां प्रदर्शयितुम् अवश्यं न शक्नोति। अतः प्रतिगम्यताम्। अस्मिन् विषये मम च रामयोर्मध्ये कलहः वर्तते। तव तु अत्र लाभनष्टविषये एव नास्ति। प्रतिगम्यतां किष्किन्धां प्रति इति सन्देशं मम वाचा प्रापयतु इति शुकं निर्दिशति रावणः। येनं सन्देशं प्रापयितुमेव शुकः समागतोऽस्ति अधुना। तस्य आन्तर्यं ज्ञात्वा, अर्थात् शुकः किं कर्तुं प्रवृत्तः अत्र इति विषयं ज्ञात्वा सर्वैः वानरैः प्रताडितोऽपि भवति शुकः। सः अभयार्थं राममेव प्रार्थयति। पुनः सः आत्मनः पक्षमुपस्थापयन् राममित्थं कथयति इति, यथा मम स्वामिना उक्तम्, अर्थात् रावणेन उक्तं तथा कर्तुमेव अहमत्र आयातः। अतः मां दूतं जानातु इति। वस्तुतः अयं भेदोपायं कर्तुमेव प्रवृत्तः, किन्तु आत्मानं दूतमिति प्रख्यापयति। एतस्मात् पूर्वमेव, अर्थात् राम अभयप्राप्तेः पूर्वमेव तस्य शरीराङ्गान् भञ्जितवन्तः वानराः। वस्तुतः तस्य पक्षौ पाक्षिकतया नष्टौ। एवमेव कथञ्चित् आत्मानं निभाल्य सुग्रीवं पृच्छति शुकः। रावणस्य सन्देशस्तु प्रेषितः, इतः लङ्कां गत्वा रावणं किमिति वदेयमहम्। वस्तुतः इदं वचनं तु रामस्य अभयप्राप्तेः अनन्तरमेव, किन्तु तावता सः प्रताडितः, शोषितः वानरैः। रामम् अभयं प्रार्थयति, रामोऽपि दूतः अयं परित्यज्यतामिति वानरान् निवारयति। ततः परं सः आकाशे उत्पत्य, अर्थात् आत्मनः प्राणरक्षणं कथञ्चित् सञ्जातमिति आत्मविश्वासः यदा प्राप्तः, सः आकाशे उत्पतति। तदानीं तस्मात् वानरसेनां पश्यन् सुग्रीवमेवं सम्बोधयति, रावणस्य सन्देशस्तु मया प्रापितः, भवतां सन्देशः तत्र प्रापणीयं, नो चेत् रावणः मां वधिष्यत्येव अवश्यम्। अतः भवतां निर्णयः कः, अभिप्रायः कः इति पृच्छति। अर्थात् रावणः मम भ्रातृसमोऽसि इत्युक्त्वा अत्र तव किमपि कार्यम् अवशिष्टं नास्ति, अतः किष्किन्धां प्रतिगम्यताम् इति यत् प्रेषितं सन्देशं प्रति प्रतिसन्देशं प्रेषणीयं खलु, तदेव पृच्छति। अतः कृपया भवदभिप्रायं प्रकटयतु इति दैन्येन प्रार्थिते सति सुग्रीवः अब्रवीति। एवं रावणस्य सन्देशस्य प्रत्युत्तरम् इत्थं सकोपं कथयति सुग्रीवः। न मेऽसि मित्रं न तथानुकम्प्यो न च उपकर्तासि न मे प्रियोऽसि, अरिश्च रामस्य सहानुबन्धस्ततोऽसि वालीव वधार्हवध्यः, वालीव वधार्हः त्वम् इति कथयति। यदि रामस्य अरिः असि तर्हि ममापि अरिः, ममापि शत्रुः त्वम् इति कथनस्य तात्पर्यं। न मे मित्रोऽसि, पूर्वं कथयति खलु रावणः, महाराजकुलोत्पन्नः त्वम्, एवञ्च मम भ्रातृसमोऽसि इति। तस्य उत्तरम् एवं कथयति, न मेऽसि मित्रं न तथानुकम्प्यो न मम उपकर्तासि न मे प्रियोऽसि। रामस्य यः सम्बन्धः त्वया सह वर्तते, तादृशसम्बन्धः एव मया सह अपि वर्तते। इतोपि कथयति,
निहन्म्यहं त्वां ससुतं सबन्धुं सज्ञातिवर्गं रजनीचरेश लङ्काञ्च सर्वां महता बलेन सर्वैः करिष्यामि समेत्य भस्मम्। अत्र सुग्रीवस्य कोपस्य तीव्रता प्रकटिता। निहन्म्यहं त्वां ससुतं, त्वाम् अर्थात् भवन्तमेव न, अपि तु बान्धवान् सर्वान् तव एवञ्च सज्ञातिवर्गं रजनीचरेश लङ्कां च सर्वां महता बलेन सर्वैः करिष्यामि समेत्य भस्म करिष्यामि इति प्रतिज्ञां करोति सुग्रीवः। एवञ्च सूर्यमण्डले वा पाताले वा यद्यात्मानं गोपयति तथापि तत्र प्रविश्य हन्मि त्वां, त्रिषु लोकेषु न तव त्राता वर्तते। वृद्धं जटायुषं हत्वा यदपराद्धं तस्य फलं त्वया भोक्तव्यमेव। एवं भाषमाणं सुग्रीववचनं शृण्वन्नपि शुकः वानरसेनायाः परिशीलनेव रतः। वस्तुतः अयं चारः न तु दूतः, गूढचारिः। तस्य वृत्तिरेव वर्तते अवलोकनं परिशीलनमिति। रामात् अभयं प्राप्त रक्षितः अयं, तथापि चारस्वभावम् अपरित्यज्य पुनः सेनामेव परिशीलयन् वर्तते इति अभिलक्ष्य अङ्गदः सुग्रीवं कथयति, भो महाराज, नायं दूतः, अपि तु अस्माकं सैन्यस्य बलाबलपरिशीलनाय रावणेन प्रेषितः चारः। अयम् अवश्यं हन्ये एव इति प्रकटयति। वानराः पुनः तत् श्रुत्वा शुकं गृहीत्वा प्रपीडयितुम् आरभन्ते। कथञ्चित् रामानुग्रहेण प्राणरक्षणं सम्पाद्य वानरैः बद्धः सन् तिष्ठति शुकः। ततः परं सेतुनिर्माणमिति घट्टः पूर्वभागे अस्माभिः दृष्टः। सेतुबन्धनानन्तरं सर्वे लङ्कायै प्रस्थिताः। लङ्कां प्राप्य बद्धं शुकं मोचयितुम् आदिशति रामः। सः गत्वा रामप्रभावं रावणं पुरतः इत्थमुपस्थाप्य कथयति, सीतां वा तस्मै अर्थात् रामाय प्रदीयताम्, अथवा युद्धस्य सिद्धतां प्रबलया रीत्या क्रियताम्। अयं सङ्ग्रामः तुभ्यम् अवश्यं सुलभं न भवेत्। अत्र अस्मिन् सङ्ग्रामे जयः तथा सुलभः नास्ति इति प्रतिपादयति शुकः। स च हन्ता विराधस्य कबन्धस्य खरस्य च सुग्रीवसहितो रामः सीतायाः पदमागतः। पुरा सः विराधं कबन्धं खरञ्च हतवान्। एते न सामान्याः, भवानेव जानाति, अत्यन्तशूराः धीराः मायाविनः। एतेषां हननमेव कृतं वर्तते रामेण पुरा। सकृत्वा सागरे सेतुं तीत्वा च लवणोदधिम् एष कक्षांसि निर्धूय धन्वी तिष्ठति राघवः। वृक्षवानरसङ्घानामनीकानि सहस्रशः गिरिमेघनिकाशानां छादयन्ति वसुन्धराम्। अत्र रामसेनायाः प्रभावः कियती बृहती सेना वर्तते इति कथयितुं प्रयतते शुकः। सर्वदा रावणस्य अयम् आत्मविश्वासः, वस्तुतः आत्मविश्वासः इति वक्तुमपि नैव शक्यते। यतोहि यदि आत्मनि विश्वासोऽस्ति तर्हि चारं न प्रेषयेत् सः, न केवलं शुकः, इतोप्यग्रे सारणः, शार्दूलः इति चारान् पुनः प्रेषयति रावणः। आत्मनि यस्य विश्वासोऽस्ति, युद्धे जयः ममैव भवति इति विश्वासः यस्य वर्तते, सः एतादृशभेदोपायं वा चारैः सन्देशप्रेषणादि कार्येषु न प्रवर्तते। वस्तुतस्तु सर्वैः ज्ञायते, यदि रामं सम्मुखीकर्तुम् अपेक्षितबलं तस्य सविधे वर्तते इति स्वयं सः विश्वसिति, तर्हि सीतामेवं छलेन न अपहरेत् सः। चारकर्मणि प्रवृत्तस्य शुकस्यापि अयमेव सन्देशः, यत् अलं विरोधेन शमो विधीयतां प्रदीयतां दाशरथाय मैथिली इति। महती सेना वर्तते कपीनाम् इति वर्णनावसरे स्वयं शुकः कपिसेना द्रष्टुं कियती अस्ति
अर्थात् तस्य प्रमाणं परिमाणं च कथं वर्तते इति वर्णनावसरे वाल्मीकिः शुकमुखात् वानरसेनायाः संख्याविवरणं दीयते। अत्र अस्माकं पूर्वजानां गणितशास्त्रप्रतिभा का इति द्रष्टव्या। अस्माकम् अद्यतनव्यवहारेषु गणनावसरे प्रयुज्यमाना अत्यधिका संख्या का इति पश्यामश्चेत् संख्या भवति आङ्ग्ले तावत् मिलियन्, बिलियन्, ट्रिलियन्, क्वाड्रिलियन् एवम् अन्ततो गत्वा डेसिलियन् इति पर्यन्तं गच्छेत्। अत्र प्रत्येकं संख्यायाः काचित् संज्ञा उक्ता। उदाहरणार्थं समसप्तघात 10 अर्थात् 10⁻⁷ कोटिः इति सर्वैः ज्ञायते। एवमेव 12घात 10 10⁻12 इत्यस्य शङ्कुः इति व्यवहारः। 17घात 10 अर्थात् 10⁻17 महाशङ्कुः इति तस्य व्यवहारः। एवमाहत्य 22घात 10 द्वित्रिंशद्घात 10 सप्तत्रिंशद्घात 10 द्वाचत्वारिंशद्घात 10 सप्तचत्वारिंशद्घात 10 द्वापञ्चाशद्घात 10 10⁻52 इति पर्यन्तं समेषां संख्यानां संज्ञा वर्तते। शुकः एवं निर्दिशति यत्र वानराणां संख्या का इत्युक्तौ सर्वं परिशील्य वयं गणनां कुर्मः तर्हि सम 49घात 10 द्वापञ्चाशद्घात 10 सप्तचत्वारिंशद्घात 10 सम 44घात 10 समचत्वारिंशद्घात 10 समचतुस्त्रिंशद्घात 10 समत्रिंशद्घात 10 समचतुर्विंशतिघात 10 समद्विंशतिघात 10 समचतुर्दशघात 10 समदशघात 10 इत्येतेषां समेषां योजनेन एतादृशी बृहती संख्या अस्माभिः प्राप्तुं शक्यते। एषा एव संख्या वानराणाम् इति रामायणे प्रमाणम् अस्माभिः द्रष्टुं शक्यते। एतादृशी सेना तत्र लङ्कायाः सीमायां प्राप्ता इति अस्माभिः अवगन्तुं शक्यते। इदं सर्वमुक्त्वा शुकः अन्ते कथयति, यदि शक्यते सीतां वा प्रदीयतां राघवाय, अथवा युद्धे पराभवं निवारयितुं महता प्रयत्नेन सिद्धतां क्रियताम् इति उपदिशति। ततः प्रयत्नः परमो विधीयतां यथा जयः स्यात् न परैः पराभवः इति शुकस्य वचनमिदम्। अधुना रामसेनां प्रत्यागच्छामः। शत्रुपुरीं प्रविश्य तत्समनन्तरं व्यूहरचना क्रियते। कस्यां दिशि कः राक्षसो भवति तं सम्मुखीकर्तुम् आत्मनः पक्षे कः तत्र भवेत् इति व्यूहरचना क्रियते। राक्षसानां पक्षतः सेनाधिपः प्रहस्तनामकः। अतः नलः वानरसेनायाः सेनाधिपतिः। सः पूर्वस्यां दिशि नियुक्तः, यतोहि अत्रैव रावणसेनाधिपतिः प्रहस्तः निवेशितः। सेनाप्रमुखयोः परस्पर अभिमुखं भवेत् इति धिया नलस्य स्थानं पूर्वस्यां दिशि निश्चितं। दक्षिणदेशे यत्र रावणेन महापार्श्वः महोदरः इति द्वौ राक्षसौ नियुक्तौ, तयोः सम्मुखीकरणाय अङ्गदः स्थापितः तत्र। रावणसैन्यस्य बलकेन्द्रीकरणं पश्चिमदिशि अधिकतया वर्तते इति कृत्वा तत्र हनूमतः स्थानम् इति निश्चितम्। अपि च तत्रैव पश्चिमे देशे इन्द्रजितः प्रवेशः निर्धारितः। उत्तरस्यां दिशि रावणं
निर्बन्धुं स्वयं रामलक्ष्मणौ स्थितौ। मध्यभागे तावत् सुग्रीवः, जाम्बवान्, विभीषणादयः स्थिताः। एवमत्र युद्धस्य सिद्धतां कुर्वन्ति वानराः। तत्रैव अपरत्र रावणः पुनः शुकसारणौ चाररूपेण वानरसेनां परिशीलयितुं प्रेषयति। तौ उभौ अपि विभीषणेन गृहीतौ भवतः पुनः धूतत्वात् रामेण मुक्तौ तौ पुनः रावणसन्निधानं गत्वा प्रदीयतां दाशरथाय मैथिली इति उपदिशतः। अत्र रामस्य धर्मबद्धता अस्माभिरवलोक्य यदा शुकसारणौ चारणौ अस्माकं सैन्यस्य स्थितिं परिशीलयितुम् आगताः सन्ति इति ज्ञात्वापि न किञ्चित् विचलति रामः। प्रत्युत कथयति, यदि दृष्टं बलं सर्वं वयं वा सुसमाहिताः, यथोक्तं वा कृतं कार्यं छन्दतः प्रतिगम्यताम्, अथ किञ्चित् अदृष्टं वा भूयस्तद्द्रष्टुमर्हतः, विभीषणो वा कार्त्स्न्येन पुनः सन्दर्शयिष्यति। यदि भवन्तः मत्सैन्यम् अर्थात् वानरसैन्यं द्रष्टुम् इच्छन्ति तर्हि परिशील्यताम्। यदि सर्वं दृष्टं तर्हि पुनः गम्यताम्। यदि अवशिष्टम् इतोपि किञ्चित् परिशीलनीयम् अस्ति इति भवन्तौ भावयतः तर्हि विभीषणः भवतोः साहाय्यार्थम् आगमिष्यति। सः प्रदर्शयति किं किं द्रष्टव्यं, तत्सर्वम् अवलोक्य पुनः गम्यतां तृप्त्या इति रामः कथयति। अयम् आत्मविश्वासः। यत्र रावणः महेन्द्रवरुणादीनपि पराजेतुं मयि सामर्थ्यमस्ति इति कथयन्नपि रामसेनां परिशीलयितुं चारान् प्रेषयति, तत्र रघुनन्दनः गृहीतान् चारान् सम्यक् परिशीलयितुं यदि किञ्चिदवशिष्टं तस्यापि सन्दर्शनाय विभीषणादीन् आदिशति। अयमेव अनयोः भेदः रामरावणयोः। अनेन युद्धे मम जयः निश्चितः इत्ययम् आत्मविश्वासः अस्माभिः अवगन्तुं शक्यते रामस्य। अधुना पर्यायेऽस्मिन् रामः रावणं सन्देशं प्रेषयति शुकसारणयोर्मुखात्। रामस्य वचनमिदं, येन बलेन सीतां मम अनुपस्थितौ खा पुरुषः सन् हतवानसि, तत्तव बलमहं युद्धे द्रष्टुमिच्छामि। न केवलं त्वम् अपि तु तव बान्धवाः सर्वेपि मिलित्वा आयान्ति। तथापि यदा मम क्रोधः मुक्तो भवति श्वः, तदा इन्द्रस्य वज्रायुधेन हताः राक्षसाः इव भवन्तः सर्वेपि प्रणश्यन्ति। एवमेनं सन्देशं रावणं प्रापयितुं कथयति रामः। भवतु अग्रे तौ शुकसारणौ गच्छतः रावणं समुद्रतीरं प्राप्तां रामसेनान्तस्य प्रासादाग्रभागात् सम्प्रदर्श्य समेषां तत्रस्थानाम् अर्थात् रामसेनायां ये सन्ति तेषां समेषां परिचयं कारयित्वा रामसन्देशमुक्त्वा स्वपक्षतोऽपि उपदिशतः शुकसारणौ। तयोः शुकसारणयोः सन्देशम् अथवा उपदेशमपि धिक्कृत्य रावणः शार्दूलं प्रमुखान् अन्यान् चारान् रामसेनां प्रति पुनः प्रेषयति। तेऽपि वानरैः प्रताडिताः रामानुग्रहेण विमोचिताः रावणं प्राप्य रामबलं निरूपयन्ति पुनः पुनः। अत्र अस्माभिः अवधेयं, युद्धाय अपेक्षितशस्त्रशास्त्रबलसंयुतः गजतुरगपदादीनां चतुरङ्गबलोपेतः मायादिविशेषशक्तिसमन्वितः सन्नपि रावणः केवलं मानवमात्राणाम् अस्त्ररहितानां वानराणां पुरतः आत्मनः विजयावकाशसंशयेन त्रिवारं चारान् प्रेषयति रामसैन्यस्य बलं तेषां व्यूहप्रत्यूहान् ज्ञातुम्। अपरत्र रामः छलेन वानरसैन्ये प्रविष्टान् चारान् सर्वान् स्वस्य
सेनायां यद्यद् द्रष्टव्यं यद्यत् परिशीलितव्यं तत्सर्वं परिशीलयितुं कथयति। करुणया वानरैः तान् रक्षित्वा लङ्कां प्रति प्रेषयति। अयमेव भेदः नायकप्रतिनायकयोर्मध्ये। अत्र समुद्रस्य अपरे तीरे अर्थात् लङ्कायाः सीमायां सुवेलनामकपर्वतः वर्तते। तत्रैव अधुना वानराणां समेषां वासः। तदानीमेव रावणः सीतां प्रलोभयितुं विद्युज्जिह्वः नामक सचिवस्य साहाय्येन रामस्य शिरः तस्य धनुः च सीतां दर्शयित्वा अर्थात् मायया कृतौ इमौ अर्थात् शिरः धनुः च तां सीतां प्रदर्शयित्वा रामः हतः इति तस्यां भ्रमाम् उत्पादयितुं प्रयतते रावणः। दीना सीता क्षणमात्रं नष्टधैर्या भूत्वा रोदिति। तत्रान्तरे अन्यसचिवैः आहूतः रावणः तस्मात् प्रस्थितो भवति। शोकसन्तप्तां वैदेहीं तदा सुरमा इति विभीषणस्य पत्नी नेदं रामस्य शिरः चापो वा स तु सुखं जीवति शीघ्रमेव त्वां नेतुम् अत्र आयास्यति। मा भैषीः इदानीं यत्त्वया दृष्टं तत्सर्वं त्वां भाययितुं मायाविनः रावणस्य कुचेष्टा इयमिति तस्याम् उत्साहं पूरयति। तदग्रे विभीषणः चतुर्भिः अनुचरैः सह विहगरूपेण उड्डयनं कृत्वा रावणव्यूहं परिशीलयितुं तस्य प्रतिव्यूहस्य रचना क्रियते रामसेनया इति पूर्वमपि अस्माभिः दृष्टम्। अत्र विभीषणः लङ्कां गत्वा कस्यां दिशि कः स्थापितः रावणेन इति परिशील्य तत्समाचारं पुनः आनयति रामं प्रति। तदुत्तरमेव वानरसेनायाः व्यूहरचना भवति। तद्दृष्टमस्माभिः। इतोप्यग्रे व्यूहरचना क्रियते। ततः परं कश्चन समयोपि भवति तयोः अर्थात् रामसेनायाः कश्चन समयः अर्थात् नियमाः युद्धे कथं वर्तितव्यं कथं न वर्तितव्यम् इत्यस्मिन् अंशे। न चैव मानुषं रूपं कार्यं हरिभिराहवे येषा भवतु न संज्ञा युद्धेऽस्मिन् वानरे बले वानरा एव पश्चिन्नं स्वजने अस्मिन् भविष्यति वयं तु मानुषेणैव सप्त योत्स्यामहे परान् अहमेव सह भ्राता लक्ष्मणेन महौजसः आत्मनः पञ्चमश्चायं सखा मम विभीषणः। कीदृशोऽयं नियमः किमर्थं नियमः इत्युक्तौ राक्षसाः वानराः अपि कामरूपिणः। यदि उभौ अपि स्वस्वरूपं परित्यज्य यथेच्छम् अन्यत् रूपं गृह्णीयुः तर्हि स्वपक्षीयाणां जनानां हननम् अस्माभिरेव स्वयं क्रियते। तन्निवारणाय अपि च यदि कश्चन वानरः नररूपे प्रकटयति तर्हि कः शत्रुपक्षीयः कः हरिसेनायाम् अङ्गः इति प्रमादः स्यात्। तन्निवारयितुम् अहं लक्ष्मणः अहं नाम अत्र रामः लक्ष्मणः विभीषणः तस्य 4 अनुचराः आहत्य 7 जनाः एव मनुष्याः। यदि अन्यः कश्चन मनुष्यः दृश्यते तर्हि सः हन्य एव इति निर्णयः स्पष्टः भविष्यति। यदि राक्षसाः वानररूपे आगच्छेयुः तत्र प्रमादस्तु अवश्यं भवत्येव, किन्तु आत्मपक्षे तावत् 7 एव मनुष्याः अन्ये सर्वेपि वानराः इति समयेन काचित् स्पष्टता तु अवश्यं भविष्यति। युद्धेषु एतादृशया सुव्यवस्थया व्यूहेण च युद्धार्थं सन्नाहः क्रियते रामेण रामसैन्येन च। तत्रैव रात्रिं क्षपयन्ति वानराः वानरसेना रामलक्ष्मणौ विभीषणः सर्वेपि अर्थात् सुवेलपर्वते। एतेषां समेषां विषयाणां सङ्ग्रहः रघुवीरगद्ये अस्मिन् वाक्ये प्रकटितः देशिकवर्यैः। चूर्णिका द्रुतगति
तरुमृग वरूधिनी विरुद्ध लंकावरोध वेपतुलास्यलीलोपदेशदेशिक धनुर्जाघोष। अत्र धृतगतिः अर्थात् धृतं नाम अतिशीघ्रम् इत्यर्थः। धृतगतिः अतिशीघ्रगत्या तरुमृगवरूधिनी। तरुमृगः, तरुः वृक्षः, मृगः जन्तुविशेषः। तरुमृगः इति वानराणां संज्ञा। तरुमृगवरूधिनी, वरूधिनी नाम सेना। तरुमृगवरूधिनी वानरसेना रुद्ध निवारित लंकावरोध लंकानिर्बन्धन वेपथुः कंपमानः लास्यलीला नारीणां नृत्यं। यदि पुरुषः नृत्यति नाट्यम् इति तस्य संज्ञा भवति। यदि नारी स्त्री काचित् नृत्यति तस्य संज्ञा भवति लास्यमिति। अत्र लास्यलीला नारीणां नृत्यम् उपदेशबोधनविषये देशिक आचार्यरूप धनुर्जाघोषा। धनुषः ज्यायाः ध्वनिः यस्य सः। आहत्य तात्पर्यम् अत्यन्तवेगेन सरमाणायाः वानरसेनायाः प्रवेशेन लङ्कानगरम् अवरुद्धं जातम्। रामधनुषः ज्याघोषेण। ज्या का भवति इति पूर्वमपि अस्माभिः चर्चितं। चापे आबद्धमानः तन्तुः ज्या इति कथ्यते। एवं तत्र रामधनुषः ज्यायाः घोषणेन, घोषः नाम ध्वनिः, तस्य ध्वनेः अन्तःपुरस्त्रीजनानाम्, अन्तःपुरे ये राक्षसीजनाः सन्ति तासां देहेषु कम्पनरूपनृत्यभङ्गिमया रावणोद्बोधनक्रियायाम् आचार्यरूपः यः श्रीरामः इत्यर्थः। अर्थात् लङ्कायाः बहिः रामः, रामसेना च वर्तते। चापे ज्यां ग्रथ्णाति रामः। तदनु तस्य टङ्कारः, धनुष्टङ्कारः इत्युच्यते, तस्य टङ्कारः क्रियते। तेन ध्वनिना लङ्कायां ये जनाः सन्ति, विशिष्य राक्षसीजनाः, तेषां हृदयेषु भयः सञ्जातः। अयमेव विषयः अत्र प्रतिपादितः। एवमत्र रात्रौ सुवेलपर्वतप्रान्ते रामलक्ष्मणसहिता समस्तवानरसेना विश्रमति इत्यत्र विरमामो वयं। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। स्वस्ति।